अयि मे प्रियाः बान्धवाः ज्योतिषप्राणाः सहृदयाः सर्वेभ्यो नमो नमः। अस्मिन् प्रकरणे भवन्तः सर्वे सामान्यरूपेण ज्योतिषशास्त्रस्य परिचयं संस्कृतभाषायां ज्ञास्यन्ति। यथा किं नाम ज्योतिषम् इत्यादि। द्युत् द्युक्तौ इति धातोः निष्पन्नं ज्योतिस्तत्त्वं प्रकाशशास्त्रमिति उच्यते अथवा प्रकाशशास्त्रम् इति उच्यते। एवं भूतं प्रकाशमानं प्रकाशशास्त्रम् इति उच्यते। अथवा एवं भूतं प्रकाशमानं ज्योतिस्तत्त्वम् आधाय रचितं ज्योतिषशास्त्रम् इति निगद्यते। अथवा अपरिमितगगनमण्डले यानि तेजोमयबिम्बानि दृश्यन्ते तानि सर्वाणि एकीकृत्य ज्योतिः इति पदेन निष्पद्यते। भवन्तः जानन्ति वेदस्य षडङ्गानि विद्यन्ते। तस्य षट्सु अङ्गेषु ज्योतिषम् अन्यतमम्। प्रत्यक्षं ज्योतिषशास्त्रं शास्त्रमिदं वेदविहितं निगूढं ज्ञानं प्रकाशयति। इष्टफलप्राप्तये यज्ञविधानाय समुचितकालं बोधयति। अतः ज्योतिषशास्त्रं कालविधानकशास्त्रम् इति उच्यते। अस्य शास्त्रस्य मूलाधाररूपेण कालगणना, मुहूर्तसाधनं, व्रतादिनिर्धारणं, वैयक्तिकं सामूहिकं शुभाशुभफलज्ञानं च इत्यादीनि बहूनि ज्योतिस्तत्त्वानि विद्यन्ते। तदर्थम् अत्र भास्कराचार्यैः प्रणीतम्। वेदा हि यज्ञार्थाभिप्रवृत्ता कालानुपूर्वा विहिताश्च यज्ञाः तस्मादिदं कालविधानशास्त्रं यो ज्योतिषं वेद स वेदयज्ञम्। अर्थात् यः ज्योतिषं स वेदः यज्ञ इति। अनेन प्रकारेण ज्योतिषशास्त्रे बहुविधानि तत्त्वानि आलोचितानि सन्ति। तत्र साररूपेण संस्कृतभाषया एतत् मया उक्तम्। अन्यया भाषया हिन्द्याम् अपि मया अस्मिन् विषये आगामिनि काले कथयिष्यते। तावत्पर्यन्तं सर्वेभ्यो नमो नमः।